आदौ मङ्गलं वदामः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमस्कारः। का वार्ता, कथं सन्ति सर्वे? उत्तमं, सर्वं समीचीनं खलु? तर्हि कर्मणि प्रय इन्दिरा महोदय, स्वागतं। कथमस्ति भवती? अहं सम्यक् अस्मि महोदय। गतसप्ताहे कक्षायाम् अहं न आगतवती। संस्कृतभारत्याः नूतनछात्रेभ्यः शिक्षकप्रशिक्षणम् आयोजितं, तत्र मया किञ्चित् स्वल्पं कार्यं कृतम्। अत्र अस्माकं पश्चिम महाराष्ट्रप्रान्तस्य अपि शिक्षण प्रशिक्षणं श्वः आरभ्य भविष्यति, तत्रापि मम किञ्चित् दायित्वम् अस्ति, अतः अग्रिमे शुक्रवासरे अस्माकं कक्षा न भविष्यति। तत्र प्रथमसत्रमेव मम अस्ति, सार्धषड्तः अष्टपर्यन्तं, नाम सार्धषड्तः सप्तपर्यन्तम् अनन्तरं कक्षा अस्ति। जूम् मध्ये वा? जूम् इति लैव, फेसबुक लाइव वा जूम मध्ये? हाँ, जूम सद्यस्क माध्यमेन जूम मध्ये एव अस्ति। घंटा त्रयम वा घंटा द्वयम वा महोदय? आदिनम अस्ति महोदय, तत्र आदिनम अस्ति, तत्र भोजनार्थम अवकाशः वर्तते, अनन्तरम अल्पाहारस्य कृते अवकाशः वर्तते घंटा, एक घंटा यावत्, अनन्तरम तु आदिनम प्रचलति। दश दिन दिनात्मक अस्ति। संभाषणं शिबिरं न, तत्र शिक्षक प्रशिक्षण वर्गः अस्ति। ये जनाः शिक्षकाः भवितुं नाम इच्छन्ति तेषां कृते अस्ति, नाम तत्र प्रक्रिया अस्ति, प्रथमं प्रवेशपरीक्षा, अनन्तरं संभाषणशिबिराणि, अनन्तरं एका लघ्वी परीक्षा अपि अस्ति, पुनः साक्षात्कार अस्ति, इंटरव्यू अपि अस्ति, अनन्तरं ते अर्हाः भवन्ति प्रशिक्षणार्थम्। अधुना अस्माकं प्रान्ते 90 वा 92 जनाः सन्ति शिक्षकः, नाम अभ्यर्थिनः सन्ति। तत्र कति जनाः आसन् महोदय? 35 जनाः। 35 नूतनछात्राः प्रायः 25 एव आसीत्, अन्य 10 छात्राः पूर्वे एव स्वीकृतवत्यः, पुनः आगतवत्यः। तादृशाः छात्राः अपि सन्ति अत्र, अपि प्रायशः 10 वा 12 छात्राः सन्ति ये पूर्वं प्रशिक्षणं स्वीकृतवन्तः, परञ्च अधुना सद्यस्क माध्यमेन न जानन्ति, अतः ते पुनः आगतवन्तः। अस्तु। चेन्नै नगरे अपि चलति एतत् प्रशिक्षणं। ओ, चलति इति मया श्रुतम्। अस्तु, तर्हि गतसप्ताहे वयं कर्मणि भूतकालस्य एकः क्त प्रत्ययः पठितवन्तः खलु, क्त प्रत्ययं यदा पठितवान् इति तवतु प्रत्ययः अस्ति, नाम तवतु रूपम् अस्ति, तत्र वान् इति निष्कास्य पठितः इति रूपं भवति, तत् कर्मणि प्रयोगे क्त प्रत्यय इति तस्य नामधेयम् अस्ति। पठितं पठितः पठिता पठितं, बालकेन पाठः पठितः इत्युक्ते कर्तरिप्रयोगे किं भवति, बालकः पाठं पठितवान्, बालकः वा बालिका पाठं पठितवती, बालिकया पाठः पठितः, बालिकया पाठः पठितः। महोदय, अहम् एककक्षां Uh,
गतवती तत्र एक उपायम् एव वदति यत्र कारण कारणम् अस्ति तत्र तृतीय विभक्ति एंड दिस गतः इज बीइंग यूज्ड एग्जांपल दावतेन बालकः रोदितः बिकॉज इफ or something. That is what I'm trying to tell is when there is a karana kartam, that is because of that reason something happens, then you can use tritiya vibhakti, and then when it is past tense you can use gataha, gataha, like that. Is that true? Balakena anandena patha patitaha. Patitaha. Yeah, when it becomes what they said was when it is reason for something, then you can use tiya. Ah, sadhanam asti atah tritiya tatra karakam asti kalu tritiya vibhakti tatra karakam kim asti sadhanam asti kalu hastena taditam hastena ta atah bhavati. Ah, that is correct. Yes, it is correct. Then you are bhavati kim vaktum icchati aham. No, aham, because tatra kakshayam te adhyapikah ye jnanam dhrutavan astu kis kim vibhakti which situation you can use. So in tritiya vibhakti, one of the reason was they gave was use tritiya all the year. And that time I was connecting the sentences were all gata jata, you know. Then I was realizing this class what we learned. So yeah, okay. Mahodaya. Ha, vadatu. Ekah samshayah asti. Ha, aham mudita asmi. Iti vakyam samyak va. Aham mudita asmi. Iti vakyam samyak asti. Ha, to tatra mudita ta pratyayah va. मुदिता हा मुदिता तत्र विशेष विशेषण विशेष्य भाव अस्ति तत्र अहम् पिपासितः अस्मि अहम् पिपासिता अस्मि तत्र विशेषण विशेष्य भाव भवती पिपासिता अस्ति अहम् पिपासितः अस्मि अहम् श्रान्तः अस्मि भवती श्रान्ता अस्ति तत्र विशेषण विशेष्य भाव अस्ति मुदिता इत्युक्ते किम् संतोष मोदनम् संतोष यथा भवती अधुना अस्ति संतोषेण व्यवहरति सुकन्या महोदय अवगत अवगच्छति अवगतं महोदय अवगतं धन्यवादः महोदय गुणसन्धि विषये एकः सन्देहः अस्ति इच्छति लङ् लकारः एच्छत् कथम् आगच्छति अप्लस् एच्छत् एव भवति किल ऐच्छत् कथम् आगति आगच्छति ऐच्छत् हा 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 तत्र गुणः अस्तु अस्तु अधिक कुत्रापि यूट्यूब मध्ये दृष्टवती महोदय व्योमा व्योमा पाठशालायाः यूट्यूब चानल् दृष्टवती तत्र किमपि पाणिनेः विशिष्ट नियमः अस्ति हा तत्र का एकं शब्दम् अस्ति येन भवति आई वृद्धि वृद्धि भवति तत्र तत्र वृद्धि भवति अतः ए एकारः तत्र प्राप्तः परञ्च ऐकारः भवति द्वयोः भवति इति मया श्रुतं कुत्रापि किञ्चित् परिशील्य अहं वक्ष्यामि अद्य कर्मणि लोटस्य किञ्चित् विचारं कुर्मः कर्मणि लोट् नाम यावत्पर्यन्तं कर्मणि लट् लकारः पठितं लट् लकारं पठितं लट् लकारः पठितः अस्माभिः अनन्तरं कर्मणि लङ् लकारः अपि पठितः अनन्तरं अधुना कर्मणि लोट् लकारस्य पठनं कुर्मः बालकः बालकः पाठं पठतु इति कर्तरिप्रयोगे अस्ति बालकः पाठं पठतु
तर्हि कर्मणि मध्ये कथं भवति बालकेन पाठः पठ्यताम् बालकेन पाठः पठ्यताम् कृपया भवान् कृपया आगच्छतु तर्हि भवान् कृपया आगच्छतु भवता कृपया आगम्यताम् भवता कृपया आगम्यताम् इति भवति पठतु इति कर्मणि कर्तरी लोट लकारे अस्ति पठतु अनन्तरं कर्मणि लट लकारे किं भवति पठ्यते पठ्यते कर्मणि लोट लकारे किं भवति पठ्यताम पठ्यताम तेषां रूपाणि एदृशा एतादृशाणि सन्ति पठ्यताम पठ्येताम पठ्यन्ताम बालकेन पाठः पठ्यताम बालकेन कविता पठ्यताम बालकेन बालकेन पाठौ पठ्येताम बालकेन पाठाः पठ्यन्ताम अनन्तरं तथैव मध्यम पुरुषे उत्तम पुरुषे पठ्यताम एक निमिष पुनः एक बार दर्शयामि अत्र केचन धातवः सन्ति तत्र पश्यतु यदा क्रियते अस्ति अस्माकं क्रू धातु अस्ति कर्तरी प्रयोगे करोति इति रूपं भवति कर्मणि मध्ये क्रियते लट्लकारे लोट्लकारे किं भविष्यति क्रियताम क्रियताम सेवकः कार्यं करोतु सेवकेन कार्यं क्रियताम सेवकेन कार्यं क्रियताम शिक्षकेन संस्कृतं उच्यते शिक्षकेन संस्कृतं उच्यताम उच्यताम कृपया वदतु संस्कृतेन वदतु कृपया उच्यताम पठ्यते पठ्यताम गम्यते गम्यताम एतादृशानि रूपाणि भवन्ति अत्र एकः अधुना पश्यतु अत्र कानिचन वाक्यानि सन्ति स्पष्टमस्ति वा दृश्यते वा अत्र अत्र पश्यतु हा स्वप्ना महोदय भवती आरम्भं करोतु बालेन वाक्यद्वयं पठतु बालेन पाठः पठ्यताम् बालेन हा अग्रे बालिकया पद्यं लिख्यताम् बालिकया पद्यं लिख्यताम् अग्रे का अस्ति द्वितीय सरस्वती महोदय भवती पठतु सरस्वती महोदय अस्ति अन्म्यूट् कृत्वा प्रेक्षकैः नाटकं दृश्यताम् प्रेक्षकैः नाटकं दृश्यताम् अत्र कर्तरी प्रयोगः कथं भवति प्रेक्षकाः नाटकं पश्यन्तु प्रेक्षकाः नाटकं पश्यन्तु कर्तरी कर्मणि प्रयोगः कथं भवति प्रेक्षकैः नाटकं पश्यन्तु किमर्थं पश्यतु प्रेक्षकैः अस्ति खलु प्रेक्षकाः बहुवचनम् अस्ति खलु प्रेक्षकाः नाटकं पश्यन्तु प्रेक्षकैः नाटकं दृश्यताम् सरस्वती महोदय अग्रिमं वाक्यम् अपि पठतु कृपया सर्वैः भोजनं क्रियताम् सर्वैः भोजनं क्रियताम् सर्वे भोजनं क्रियन्तु कुर्वन्तु कुर्वन्तु सारी कुर्वन्तु कुर्वन्तु इन्दिरा महोदय भवती स्वीकरोतु अग्रिम फर्स्ट जाने सर्वे इदि थर्ड एनका हेलो ओ छात्रेण लेखनी आनीयता छात्रः लेखनीम आनयतु छात्रः लेखनीम आनयतु उत्तमम् अग्रे शिशुना शिशुना क्षीरं पीयताम् शिशुः क्षीरं पिबतु
शिशुः क्षीरं पिबतु इति कर्तरि मध्ये भवति शिशुना क्षीरं पीयताम् अग्रे जयन्ती महोदय भक्तैः देवः नम्यताम् भक्ताः देवः देवं नमतु भक्तः देवः देवं नमतु नमन्तु रसिकैः अनमन्तु क्षम्यतां भक्तैः अस्ति भक्ताः क्षम्यतां भक्ताः देवः नमन्तु देवं नमन्तु अग्रे रसिकैः रसिकैः गानं श्रूयतां रसिकाः गानं श्रूयन्तु श्रूयतु नो श्रूयन्तु रैट् शृण्वन्तु शृणोति शृण्वन्तु अस्तु कर्तरी प्रयोगस्य अत्र प्रयोजनं नास्ति तत् त्यजामः अत्र केवलं कर्मणि मध्ये एव वक्षामः अश्व कस्य अस्ति राममूर्ति महोदय भवान् स्वीकरोतु अश्वाभ्यां रतः उद्यतां ऊह्यतां ऊह्यताम् अश्वाभ्याम् अश्वाभ्यां रथः ऊह्यताम् अश्वाभ्यां तृतीया अश्वाभ्यां तृतीया तृतीया सो अश्वद्वयम् अस्ति अतः अश्वाभ्यां रथः ऊह्यताम् ऊह्यताम् इत्युक्ते किम् अश्वाभ्यां रथं अश्वाभ्यां रथम् तत्र मूलधातुः अस्ति वहति तत्र कर्मणि रूपम् अस्ति ऊह्यते अनन्तरं लोट् लकारे अस्ति ऊह्यताम् अश्वाभ्यां रथः ऊह्यताम् अश्वाभ्यां रथम् अहं प्रयत्नं करोमि कर्मणि नो कर्तरि वाक्यम् अहं एकनिमिषं महोदय अधुना दर्शयामि अत्र वहति वचति वहति मीन्स् फ्लो राइट् फ्लो एकनिमिषं वदति अत्र यत्र कुत्रापि वहति व इति वकारः अस्ति धातोः धातौ तर्हि तस्य उकारः भवति ऊह्यते इति कर्मणि रूपं भवति वचति वचति इस् टु स्पीक् वदति इत्युक्ते उच्यते उच्यते अनन्तरं वदति उद्यते परञ्च अत्र अर्थसमानम् अस्ति अतः उच्यते समानमेव वसति ऊष्यते इति भवति तर्हि अत्र वहति इति अस्ति ऊह्यते इति अस्ति कर्तरी लट् लकारे कर्मणि लट् लकारे तस्य किं भवति कर्मणि लोट् मध्ये पठन्तु अश्वौ रथं वहताम् अश्वाभ्यां रथः ऊह्यताम् ऊह्यताम् अश्वाभ्यां रथः ऊह्यताम् स्पष्टमस्ति वा अवगतम् अग्रिमं वाक्यं स्वीकरोतु राममूर्ति महोदय
अधुना रूपं कथं सिद्ध्यति इति भवतु अत्र दत्तमस्ति सेवताम् आत्मनेपदिनः लोटी लोटी इत्युक्ते लकारे लोटी पचतु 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 अत्र पचतु अस्ति अत्र पश्यतु आत्मनेपदी अपि पच्यते सेव्यतां पठ्यतां लिख्यतां This is a bit confusing, Mahodaya. Grihini. Astu, what is confusing? No, I mean, like, we'll get sometime distracted with the Atmanepadi Dhatu, right? Tam, Atra Api Tam, and Karmani Api, Lot Karmani Api Tam, ending with Tam. Ha. Amam. Paranja Atra Yakara Hasti, Tatra Yakara Hanasti, Uttamam. Tatra Asti, Kar Atmanepadi Dhatavaha. लोट लकारस्य रूपं कथं भवति वन्दताम् अत्र किम् अस्ति वन्द्यताम् यकारः अस्ति यकारः उत्तमं प्रथमं पुरुषे द्वितीयविभक्ति द्वितीया प्रथमं पुरुषे द्विवचनं ताम् भविष्यति तत्रापि ताम् भविष्यति परञ्च यकारः अस्ति वन्द्यताम् वन्दताम् वन्द्यताम् यकारः अतिरिक्तः अस्ति कस्य क्रमः अस्ति पञ्चमः अनिल कुमार महोदय अनुपस्थितः अस्ति कार्तिक महोदय भवान् करोतु अत्र त्रीणि वाक्यानि नाम त्रयः त्रीणि उदाहरणानि करोतु अस्तु नी धातु या योज्यतां नियतां नियतां इति रूपं सिद्ध्यति अग्रे दीयते दीयते दा धातु दी दी योजे योजनम या योजनम ताम दीयताम दीयताम श्रूयते श्रूयते श्रू धातु श्रू योजनम या योजनम ताम श्रूयताम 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 एकं वाक्यं करोतु नियताम वा दीयताम वा श्रूयताम इति धनिकेन भिक्षुकाय धनं दीयताम् धनिकेन भिक्षुकाय धनं दीयताम् उत्तमम् अधुना एकं वाक्यम् अहं वदामि कर्तर्यां भवान् तस्य कर्मण्यां करो नाम कर्मणि करोतु किं श्रूयते बालकः श्लोकं शृणोतु बालकेन श्लोकः श्रूयताम् बालकः श्लोकान् शृणोतु बालकेन श्लोकैः बालकेन श्लोकाः बालकेन श्लोकाः श्रूयन्ताम् बालकेन उत्तमं बालकेन श्लोकाः श्रूयन्ताम् उत्तमं अग्रे कस्य क्रमः अस्ति सप्तमः लक्ष्मी महोदय भवती स्वीकरोतु उद्यते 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 उद्यताम् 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 इत्युक्ते तस्य मूलधातु किम् अस्ति वद् वद् वदति अस्ति रूपं कर्तरी कर्तरी मध्ये अत्र कर्मणि मध्ये उद्यते अग्रे गम्यते गम्यते गम्यताम् गम्यते गम्यताम् अनन्तरं तीर्यते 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 इत्युक्ते किं लक्ष्मी महोदय तरति तरति उत्तमं बालकः नदीं तरति बालकेन नदी तीर्यते बालकेन नदी नदी तीर्यताम् तीर्यताम्
अग्रे कस्य अस्ति क्रमः नवमः सुकन्या महोदय अस्ति वा जयलक्ष्मी जया अस्ति एकनिमिषः नव गीता अस्ति वा आम महोदय हां भवती स्वीकरोतु कृपया अत्र इतः परम इतः अग्रे क्रियते क्रियते किं भवति रूपं किं भवति क्रियताम क्रियताम खाद्यते खाद्यताम खाद्यताम अनन्तरं ह्रियते ह्रियताम ह्रियताम तस्य कर्तरी मध्ये हरति इति रूपम् अस्ति हरति ह्रियते ह्रियताम एकं वाक्यं करोतु गीता महोदय क्रियताम इति करोतु कृपया वाक्यं करोतु भवती कृपया वाक्यं करोतु अस्य वाक्यस्य कर्मणि मध्ये रूपांतरं करोतु भवती कृपया वाक्यं करोतु मया मया वाक्यं क्रियताम मया वाक्यं क्रियताम क्रियताम भवती वाक्यानि करोतु मया वाक्यानि क्रियन्ताम मया वाक्यानि क्रियन्ताम क्रियन्ताम मया वाक्यानि क्रियन्ताम हां अग्रे सुकन्या महोदय भवत्या उच्यताम अत्र कृष्यते सुकन्या महोदय अनम्यूट कृत्वा वदतु अस्ति वा हां अस्ति अस्ति क्षम्यताम म्यूट मध्ये आसीत् हां अस्तु कृष्यते हां एक निमिषं खाद्यते हां कृष्यते कृष्यताम कृष्यताम हां स्मर्यते स्मर्यताम स्मर्यताम उत्तमम् पूज्यते पूज्यताम पूज्यताम बालकः श्लोकं स्मरति बालकेन श्लोकः स्मर्यताम बालकेन श्लोकः स्मर्यताम बालकाः श्लोकान् स्मरन्ति बालकैः श्लोकाः स्मर्यन्ताम स्मर्यन्ताम उत्तमम् अनन्तरं पूज्यते भक्ताः देवान् पूजयन्ति वा पूजयन्तु भक्तैः देवाः पूज्यन्ताम पूज्यन्ताम उत्तमं पूज्यन्ताम अग्रे जया महोदय भवत्या उच्यताम उच्यते इज इट पूज्यते आई शुड डू हां यू शुड डू पाल्यते पाल्यते ओके पाल्यते पाल्यताम पाल्यताम एकः संशयः एकं संशयम् अस्ति कृष्यते इत्युक्ते करोति राइट कर्षति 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 कृषकः क्षेत्रं कर्षति कर्षति हलेन चालयति हलेन कर्षति पाल्यते पाल्यताम प्राप्यते प्राप्यते प्राप्यताम प्राप्यताम प्रणम्यते प्रणम्यते प्रणम्यताम प्रणम्यताम उत्तमम् प्रणम्यते प्रणम्यताम अत्र कर्तरी मध्ये कथं भवति प्रणमयति प्रणमयति इति भवति अतः प्रणम्यते प्राप्नोति न प्रणम प्रणमामि इत्युक्ते प्रणमामि प्रणम्यते अत्र किमस्ति प्राप्यते हां भवती करोतु एकं वाक्यं प्राप्यते प्राप्यताम वा पाल्यते पाल्यताम पाल्यताम जनाः जनाः नियमान पालयन्ति नियमान पालयन्ति जनाः नियमान पाल जनाः नियमान पालयन्ति अत्र करोतु पालयन्ति जनैः नियमाः पाल्यते
पाल्यन्ताम् पाल्यन्ते इति लट् लट् लकारे भवति अधुना लोट् मध्ये करोतु परिवर्तनं पाल्यन्ताम् पाल्यन्ताम् नियमाः अस्ति अतः पाल्यन्ताम् कर्मपद अनुसारेण क्रियापदं भवति कर्मणि प्रयोगे अग्रे कस्य क्रमः अस्ति मम क्रमः हाँ करोतु राजश्री महोदय गीयते गीयताम् त्यजते त्यजताम् गृह्यते गृह्यताम् गृह्यन् गृह्यताम् गृह्यते गृह्यन् गृह्यताम् गीयते गीयताम् त्यजते त्यजताम् गृह्यते गृह्यताम् करोतु वाक्यमेकं राजश्री महोदय गायिकाः गीतं गायन्तु गायिकाः गीतं गायन्तु इति आज्ञा वा विनन्ति अस्ति कर्तरी मध्ये तस्य कर्मणि मध्ये करोतु परिवर्तनं गायिकैः अत्र गायिकाः अस्ति गायिकाभिः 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 गीतं गीयताम् गीयताम् त्यजताम् गृह्यताम् अधुना प्रश्नः अस्ति अस्य उपयोगः कुत्र भवति कर्मणि लोट्लकारस्य उपयोगः कुत्र भवति पश्यतु एकः संस्कृतकार्यक्रमः अस्ति तत्र नैकाः विद्वांसः आगच्छन्ति ये व्याकरणे निपुणाः वा शास्त्रे निपुणाः तैः सह कथं वक्तव्यम् अस्माभिः नाम वयं सर्वे सामान्य संस्कृत अनुरागिणः खलु यदा वैयाकरणः आगच्छति यदा साक्षात् पाणिनि महर्षि अत्र अवतरति तर्हि वयं तेन सह कथं वार्तालापं करिष्यामः कृपया आगम्यताम् पाणिनि महोदय अस्ति खलु कृपया आगच्छतु इति वक्तव्यम् अस्ति वा कृपया आगच्छतु इति नास्ति कृपया आगम्यताम् कृपया भवद्भिः आगम्यताम् इति अस्ति तत्र कर्मणि कर्मणि मध्ये आधारः अधिकं वा आधारम् अधिकमस्ति आम् अधिकमस्ति वा यथा यथा ये शास्त्रे निपुणाः वा ये पण्डिताः वा ये किमपि नाम ये ये तन्त्रज्ञाः वा ये सम्यक् किमपि जानन्ति तत्र यत्र आदरः अस्ति तत्र कर्मणि लोटस्य प्रयोगम् अधिकं भवति कृपया उच्यतां नाम महोदय अस्ति अतिथिमहोदय अस्ति सः आगच्छति अस्माकं कार्यक्रमे महोदय कृपया मार्गदर्शनं क्रियतां नाम भवता मार्गदर्शनं क्रियतां वा भवद्भिः मार्गदर्शनं क्रियतां इफ् यु वाण्ट् टु गिव् इवन् मोर् रिस्पेक्ट् इन्स्टेड् आफ् सेयिङ्ग् भवता मार्गदर्शनं क्रियतां भवद्भिः मार्गदर्शनं क्रियताम् तत्र कर्मणि लोटस्य प्रयोगं भवति अनन्तरम् इफ् यु सी द चाम्पियन्स् संस्कृत चाम्पियन्स् दे विल् आल् से कृपया उच्यताम् इवन् वित् अस् दे विल् से कृपया उच्यताम् कृपया वाक्यम् उच्यताम् इफ् यु सी सम् वीडियोस् आन् यूट्यूब् स्पेशलि फ्रम् बेङ्ग्लूर् यु नो फ्रम् कर्नाटक सैड् दे विल् आल् यूस् कर्मणि लोट् वेरि इण्ट्रेस्टिङ्ग् टु सी देट् डिफ़रेन्स् सो देट् इस् वेर् कर्मणि लोट् इस् जनरलि यूस्ड् अस्तु एतत्तु सर्वं जानीमः अत्र अभ्यासः अस्ति वा स्वप्ना महोदय भवती आरम्भं करोतु रजकैः हा गोविन्देन कन्दुकः क्षिप्यतां क्षिपति अस्ति हा क्षिपन्तु हा कर्मणि मध्ये किं भवति क्षिप्यतां क्षिप्यन्तां गोविन्देन कन्दुकः क्षिप्यतां हा स्वप्ना महोदय भवती करोतु रजकैः वस्त्राणि क्षाल्यतां रजक अत्र वस्त्राणि अस्ति वस्त्राणि क्षाल्यन्तां क्षाल्यन्तां अत्र वस्त्रमस्ति चेत् किं भवति रजकैः क्षाल्यतां क्षाल्यताम् उत्तमं क्षाल्यतां रजकैः वस्त्राणि क्षाल्यन्ताम् इति भवति
अनन्तरं अयम् करोतु कुलालेन घटः क्रियताम् हा कुलालेन घटः क्रियताम् यदा घटाः भवति चेत् किं भवति कुलालेन घटाः क्रियन्ताम् घटौ अस्ति चेत् घटद्वयम् अस्ति कुलालेन घटौ क्रियेताम् क्रियेताम् कुलालेन घटौ क्रियेताम् कुलालेन घटाः क्रियन्ताम् क्रियन्ताम् अग्रे कस्य अस्ति इन्दिरा महोदय भवती राज्ञा प्रजाः पाल्यताम् राज्ञा प्रजाः पाल्यन्ताम् प्रजाः पाल्यन्ताम् राजा राज्ञा प्रजाः पाल्यन्ताम् अत्र राज्ञा इति तृतीया विभक्तौ एकवचने अस्ति राजन् इति मूलशब्दम् अस्ति अत्र अग्रे जयन्ती महोदय साहसिभिः सारी साहसिभिः पर्वतः आरुह्यताम् उत्तमम् आरुह्यताम् पर्वताः अस्ति चेत् किं भवति आरुह्यन्ताम् साहसिभिः पर्वताः आरुह्यन्ताम् उत्तमं राममूर्ति महोदय बलिवर्धाभ्यां सकटः ऊह्यताम् उत्तमम् ऊह्यताम् शकटः ऊह्यताम् शकटाः सकटाः ऊह्यन्ताम् ऊह्यताम् उत्तमम् बलिवर्धः अत्र बलिवर्धः इत्युक्ते किम् अहं न जानामि महोदय बलिवर्धः इत्युक्ते आङ्ग्लभाषायां किं वदामि आक्स् इति अस्ति खलु अग्रे कस्य क्रमः अस्ति कार्तिक् महोदय भवान् स्वीकरोतु लोकेन लोकेन वार्ता ज्ञायताम् ज्ञायताम् लोकेन वार्ताः वार्ताः ज्ञायन्ताम् ज्ञायन्ताम् उत्तमम् अग्रे वार्ते भवति चेत् ज्ञायेताम् वा ज्ञायेताम् नाम वार्ताद्वयम् अस्ति चेत् ज्ञायेताम् कस्य क्रमः अस्ति मम अवसरम् सर्वैः जयशब्दः घोषति शब्दः महोदय घोषति शब्दः अस्ति घुष्यते घुष्यताम् जयशब्दः घुष्यताम् घोष्यताम् अत्र घुष्यते न भवति घोष्यते इति भवति घोष्यताम् घोष्यताम् सर्वैः जयशब्दः घोष्यताम् अग्रे कस्य क्रमः अस्ति मम क्रमः गीता महोदय शालिनी शालिनी नलिनीभ्यां कविते उत्तमं विरच्येताम् शालिनी नलिनीभ्यां कविते विरच्येताम् अत्र कर्ता कः अस्ति महोदय अत्र द्वयो शालिनी नलिनी द्वयो अपि कर्ता शालिनी नलिनीभ्यां कविते विरच्येताम् विरचेताम् इत्युक्ते पठति वा रचयति नाम कवितानां निर्माणं करोति विरचयति धन्यवादः अग्रे सुकन्या महोदय भक्तैः भगवद्गुणाः कीर्त्यन्ताम् कीर्त्यन्ताम् उत्तमम् गुणाः कीर्त्यन्ताम् नाम तस्य कीर्तनं क्रियताम् अग्रे जया महोदय एकः प्रश्नः अस्ति महोदय पृच्छतु अत्र शालिनी नलिनीभ्यां कविते विरच्येताम् कर्तरि प्रयोगः यदि वयं कर्मणि प्रयोगः
कर्तरी प्रयोगम इति वक्तुं चेत् शालिनी नलिनी नलिन्योः नलिन्यौ कविते विरचितां भविष्यति वा हाँ विरचितां विरचतु विर विरचतां विरचन्तु विरचतां शालिनी नलिनी नलिन्यौ कविते विरचत विरचतां इति भवति should kavite not change it even if it changes it remains kavite kal kavite only kavite sorry ha jaya mahoday bahuti swikartu dashamam vakyam ha unmute krutu avadatu ha krushakaihi no krushaka no, I can't see it so it's like aduna drushyate va krushakaihi krushakaihi bhumihi krushyati krushyati krushyate krushyate krushyante atra asti khalu purva matra pathitam khalu kimasi tatra अत्र अस्ति खलु कृष्यते कृष्यते कृष्यतां करोतु कृषकैः भूमिः भूमिः कृष्यतां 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 भूमिः कृष्यतां महोदय एकः प्रश्नः अस्ति अत्र प्रीवियस् स्लाइड् मध्ये उद्यते मध्ये इति क्रियापदम् अस्ति खलु उद्यते उद्यते उद्येतां उद्यते उद्यतां उद्य सॉरी उद्यतां इफ् इट् इस् उद्यतां लोट् कर्तरी मध्ये उद्यताम् अस्ति चेत् कर्मणि लोट् मध्ये कथं भवति कर्मणि मध्ये किमस्ति कर्मणि कर्तरि मध्ये किमस्ति उद्यते कर्तरि कर्मणि मध्ये अस्ति कर्तरि मध्ये तस्य रूपं किमस्ति वदति अस्तु अस्तु तत्र वकारस्य उकारः भवति किञ्चित् असाधारणधातुः अस्ति अतः वकारस्य उकारः भवति उद्यते इति भवति उद्यता अस्तु धन्यवादः महोदय भवतः साहाय्यम् आवश्यकम् भवता साहाय्यकम् किं कुत्र आवश्यकम् अत्र एकः ट्रान्स्लेशन् अस्ति महोदय हौ शुड् ऐ रैट् अ लिटिल् गर्ल् क्रैड् फार् नो रीज़न् आर् यु केन् से विदौट् रीज़न् द लिटिल् गर्ल् शेड् करोतु कार्तिक महोदय अनुवादं करोतु कारणं विना बालिका रुदितवती रोदितवती रोदितव्यं रोदितवती महोदय यदि अहं सृज धातु फॉर शेड इफ आई वांट टू अहम आई मीन लाइक यदि अहम सृज धातु उपयोगम कर्तुम इच्छामि चेत कथम भवति सृज धातु सृज इत्युक्ते इज टू क्रिएट तत्र सृज कथम उपयोगम करोति एक निमिषं महोदय आई जस्ट एक निमिषं इति वक्तुं शक्यते अश्रुणि स्रवन्ति इति वक्तुं शक्यते नेत्राभ्याम अश्रुणि स्रवन्ति सो दे ट्रिकल डाउन यू नो दैट इज व्हाट यू कैन से अस्तु तावत् पर्यन्तं अग्रे गच्छामः अत्र अस्तु अस्तु महोदय अत्र राजश्री महोदय भवती एकं वाक्यं स्वीकरोतु हां राजश्री महोदय भवती करोतु सेविका
सेविका गृहकार्याणि करोतु सेविकया गृहकार्याणि क्रियन्ताम् क्रियन्ताम् उत्तमम् अग्रिमं वाक्यमपि स्वीकरोतु अशक्तः अशक्तः सौलभ्यं प्राप्नोतु अशक्तेन सौलभ्यं सौलभ्यः सौलभ्यं सौलभ्यं प्राप्नोतु प्राप्नोतु इति कर्तरि मध्ये अस्ति खलु कर्मणि मध्ये किं भवति प्राप्यतां भवति प्राप्यताम् अशक्तेन सौलभ्यं प्राप्यताम् उत्तमम् स्वप्ना महोदय भवती स्वीकरोतु आरक्षिणः चोरान् निगृह्णन्तु आरक्षेण चोराः निगृह्णन्तु गृह्णाति गृह्यते इति अस्ति खलु निगृह्यताम् निगृह्यन्ताम् सैनिकाः राष्ट्रं रक्षन्तु सैनिकैः राष्ट्रं रक्ष्यन्ताम् रक्ष्यताम् राष्ट्रं रक्ष्यताम् सैनिकैः राष्ट्रं रक्ष्यताम् रक्ष्यताम् उत्तमम् सरस्वती महोदय भवती स्वीकरोतु बालिकाः गीतं गायन्तु बालिकाभिः गीतं गीतं गीयताम् उत्तमं गीयताम् पितरः कुपुत्रान् दण्डयन्तु पितरः अत्र बहुवचने अस्ति तर्हि तृतीया बहुवचने किं भवति पितृभिः उत्तमं पितृभिः कुपुत्राः उत्तमं दण्डयन्ताम् तत्र दण्डयति इति कर्तरि मध्ये अस्ति दण्डयति तस्य कर्मणि मध्ये किं भवति रूपं चोरयति चोर्यते सूचयति सूच्यते यति इति त्यजतु अनन्तरं यकारः तत्र योजयतु तर्हि किं भवति दण्डयति दण्ड्यते अनन्तरं दण्ड्यताम् पुत्राः सन्ति अतः दण्ड्यन्ताम् पितृभिः पुत्राः पितृभिः अत्र मातरः अस्ति चेत् किं भवति सरस्वती महोदय मातरः मातृभिः उत्तमं मातृभिः कुपुत्राः अत्र पितरः पुत्रीः दण्डयन्तु अस्ति चेत् किं भवति पितृभिः पुत्रीः पुत्रीः अत्र पुत्रीः पुत्रीः पुत्री नदी नद्यः पुत्र्याः पुत्र्यः पुत्र्यः पुत्र्य नद्यः पुत्र्यः सेम् थिङ्ग् दण्ड्यन्ताम् उत्तमं दण्ड्यन्ताम् पितृभिः पुत्र्यः दण्ड्यन्ताम् उत्तमम् अग्रे इन्दिरा महोदय भवती महोदय एकः संशयः अस्ति महोदय आरक्षिणः इति अस्ति खलु बहुवचनं तो आरक्षिभिः वा अत्र आरक्षिभिः भवति क्षम्यतां मया दोषः कृतः आरक्षिभिः भवति तत्र
अत्र नकार अत्र एतादृशम् अस्ति आरक्षिण इति अस्ति तस्य प्रथमान्तं रूपं किम् अस्ति आरक्षिणः अत्र तृतीयान्तम् आरक्षिभिः क्षम्यतां तत्र दोषः मया कृता आरक्षिणा इति न भवति आरक्षिभिः किं दृष्टम् अत्र आरक्षिभिः चोराः निगृह्यन्ताम् अग्रे कस्य इन्दिरा महोदय अर्चकः पूजां करोतु अर्चकेन पूजा क्रियताम् अर्चकेन पूजा क्रियताम् उत्तमम् अत्र अर्चकः पूजाः करोतु अस्ति चेत् किं भवति अर्चकेन पूजाः क्रियन्ताम् उत्तमम् अग्रिमं वाक्यं स्वीकरोतु अग्रजः अनुजां नयतु अग्रजेन अनुजाः नीयन्ताम् उत्तमम् कार्तिक् महोदय भवान् स्वीकरोतु कार्तिक् न जयन्ती महोदय अस्ति अहम् अस्मि महोदय भवती एव माता शाकान् क्रीणातु मात्रा शाकाः क्रियन्ताम् उत्तमं शाकाः क्रियन्ताम् उत्तमं सिंहः मृगान् खादतु सिंहेन मृगाः खाद्यन्ताम् अत्र माता शाकान् क्रीणातु अस्ति अत्र मातरः शाकान् क्रीणन्तु अस्ति चेत् किं भवति मातृभिः शाकाः क्रियन्ताम् अत्र पितरः शाकान् क्रीणन्तु अस्ति चेत् पितृभिः शाकाः क्रियन्ताम् उत्तमं पितृभिः शाकाः क्रियन्ताम् राममूर्ति महोदय स्वीकरोतु क्रियन्ताम् तत्र क्री दीर्घः अस्ति अत्र क्रियन्ताम् अस्ति क्रियते तत्र क्री दीर्घः अस्ति करोतु क्रियते अस्ति खलु तत्र क्री ह्रस्वक्री अस्ति ह्रस्व इकारः अस्ति अत्र क्रियते क्रियन्ताम् क्रीणातु क्रीणीताम् इति क्रीणि इति न भवति अहं न जानामि जस्ट् आस्किङ्ग् क्रीणीताम् क्रीयते न क्रीणन्तु क्रीणीताम् ऐ एम नॉट श्योर ऐ एम जस्ट अत्र धातु य ताम् तो क्रियतामेव क्रियतामेव शाकाः क्रियन्ताम् तत्र क्री दीर्घः भवति क्रीणन्ताम् न भवति सिंहः धेनुः क्षीरं ददातु धेनुः धेनुना क्षीरं दीयताम् क्षीरं दीयताम् उत्तमं ते जलं पिबन्तु तैः जलं जलं पीयताम् जलम् एकवचने अस्ति तैः जलं पीयताम् कार्तिक् महोदय भवान् स्वीकरोतु सा
मुखं प्रक्षालयतु तया मुखं प्रक्षालयताम प्रक्षाल्यताम प्रक्षाल्यताम क्षम्यता तया तया मुखं प्रक्षाल्यताम सा पादे प्रक्षालयतु पादः अस्ति खलु पादौ क्षम्यतां सा पादौ प्रक्षालयतु तया पादौ प्रक्षाल्येताम् उत्तमं महोदय तया पादौ प्रक्षाल्येताम् उत्तमं अग्रिमं वाक्यमपि स्वीकरोतु मुकुन्दः स्वमित्रम् आहूयताम् आह्वयतु इति अस्ति कर्तरि प्रयोगे अधुना कर्मणि मध्ये करोतु मुकुन्देन मुकुन्देन स्वमित्रम् आहूयते इति अस्ति लट् लकारे आहूयते आहूयताम् आहूयताम् मुकुन्देन स्वमित्रम् आहूयताम् अधुना वाक्यपरिवर्तनं करोमि मुकुन्दः किं भवति स्वमित्राणि आह्वयतु मुकुन्देन स्वमित्राणि आहूयन्ताम् आहूयन्ताम् उत्तमम् अग्रिमः कस्य क्रमः अस्ति लक्ष्मी महोदय कपिः वृक्षम् आरोहतु कपिना वृक्षम् आरुह्यताम् वृक्षः आरुह्यताम् आरुह्यताम् उत्तमम् अग्रे गुरवः विद्यालयं गच्छन्तु गुरुभिः विद्यालयः गम्यताम् उत्तमं गुरुभिः विद्यालयः गम्यताम् उत्तमम् अग्रे कस्य क्रमः अस्ति मम क्रमः अस्ति हा करोतु गीता महोदय गावः तृणानि चरन्तु गावः तृणानि चरन्तु गोभिः उत्तमं गोभिः तृणानि चर्यन्ताम् तृणानि चर्यन्ताम् गावः तस्य प्रातिपदिकं किम् अस्ति गीता महोदय गौधातु धातु न प्रातिपदिकं धातु नास्ति गावः इति किम् अस्ति गावः इत्युक्ते धेनु धेनवः गो गो प्रातिपदिकं किम् अस्ति गौ इति प्रातिपदिकम् अस्ति गौ तस्य रूपाणि वदन्तु तस्य रूपाणि वदन्तु गावौ गावः द्वितीयान्तम् गावम् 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 गावौ गावौ गाहा महोदय गाम गावौ गाहा गाम गावौ गाहा अनन्तरं तृतीयान्तम् गवा गोभ्यां गोभ्यः गोभिः गोभिः चतुर्थं चतुर्थी विभक्तु गवे गाभ्यां गोभ्यां गोभ्यां गोभ्यः गोभ्यो पञ्चमन्तम् गोः गोभ्यां गोभ्यः गोः गोः गो गोः भवति वा गवोः भवति गवोः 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 गवाणां
गवानाम अनंतरम गवाम महोदय हाँ गवाम गवाम क्षम्यताम अहमपि विस्मृतवान् वस्तुतः अनंतरम सप्तम्यांतम इंदिरा महोदय जानाति वा गवी गोभ्याम गवी गवोः गोशु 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 हे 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 गोहो हे गवौ हे गव हे गाहा इति संबोधन हे हे गौहु हे गौहु हे गावौ हे गावः हे गावः हे गावः हे गावः एषः शब्दः स्त्रीलिंगे अपि च प्रचलति पुल्लिंगे अपि प्रचलति नाम यदा गौहु इति स्त्रीलिंगे अपि अस्ति नाम फीमेल काउ इज आल्सो गौहु मेल काउ इज आल्सो गौ ओ तथा भवति नाम शब्द विशेषः अस्ति रूपमपि समानं वा रूपमपि समानं आम् अस्तु हाँ अस्तु तर्हि अग्रे गच्छामः अत्र गावः हाँ साधवः साधवः सदुपदेशं कुर्वन्तु हाँ साधुः साधुभिः साधुभिः सदुपदेशं क्रियताम् उपदेशं क्रियताम् क्रियताम् उत्तमं हाँ सुकन्या महोदय भवती स्वीकरोतु जनाः जनाः चित्राणि पश्यन्तु जनैः चित्राणि दृश्यन्ताम् उत्तमम् अग्रे सर्वे पापकर्माणि त्यजन्तु सर्वैः पापकर्माणि त्यज्यन्ताम् त्यज्यन्ताम् उत्तमम् त्यज्यन्ताम् इति भवति जया महोदया तावत्पर्यन्तं समाप्तम् अत्र एका कथापि अस्ति महोदय एकः संशयमस्ति लैक् पश्यधातु तव्यतनियर् मध्ये द्रष्टव्यम् अनियर् मध्ये किं भवति महोदय दर्शनीयः वा अनियर मध्ये हां मध्ये द्रष्टव्यं दर्शनीयम् इंद्रा महोदय दर्शनीयम् इति भवति खलु दर्शनीयं द्रष्टव्यं दर्शनीयम् यत्र दर्शयति दर्शितव्यं दर्शनीयं तत्र द्वयोपि भवति खलु अत्र पश्य धातु मध्ये द्रष्टव्यं दर्शनीयम् हाँ पश्यति दर्शयति निजंत रूपम अस्ति तत्र पश्यति अहम् सूर्योदयं पश्यामि महोदयः माम् सूर्योदयं दर्शयति गीता महोदय महोदय तत्र ऐ मीन लाइक क्लेशः भवति खलु दर्शनीयं ऐ मीन लाइक शोन बाय समवन दर्शयति दर्शनीय तत्र भेद अस्ति किम दैट इज व्हाट आई मीन लाइक इट वाज कॉन्फ्लिक्टिंग आई वाज थिंकिंग लाइक एनीथिंग आई एम लाइक आई डिडंट गेट द वर्ड दैट्स व्हाई आई आस्क्ड मोर दैट हां सो अत्र पश्यति दर्शयति स्वपश्यति हां अन्यः स्व आत्मनम दर्शयति So, darshayati is nijantam. Did you understand this? I understand, Mohdaya, but shown by someone, karmani madhe should be shown by someone. Is darshaniyaha? No, haan, darshaniyaha, should be seen. Haan. Atra aham pashyami, maya drashtavyam, maya... Darshaniyam. Maya darshaniyam. मया चित्रपटं द्रष्टव्यं सो द मूवी शुड बी सीन बाय मी मया चित्रपटं दर्शनीयं द मूवी शुड बी सीन बाय मी सो वेयर इज द क्लेश नाउ
Mohode. She's asking the movie should be shown by shown me. By someone, Mohodaya. Darshaniyam. Darshaniyam. Astu, astu. I got it. Yeah, that is what. Tatraeva klesha asi. Astu, astu. Nich pratyaya bhavishyati. Nich pratyaya asti. Atra, esha katha swikarani hava? Aam, Mohodaya. Ek kinchi dirgha asti prayasha. अधुना जय महोदय यहाँ क्रम अस्ति हाँ महोदय पठतु जय लोभः परमः शत्रुः लोभः परमः शत्रुः अग्रे पठतु कस्मिंश्चित् ग्रामे हरिदत्त नाम दरिद्रः ब्राह्मणः निवसति स्म तेन भिक्षावृत्या जीविका उपार्ज्यते स्म यदा तया वृत्या तस्य परिवारस्य भरणपोषणं सम्यक् न संभवत् तदा तेन कृषिकार्यम् अक्रियत कठिनं श्रमं कुर्वता अपि तेन कृषिकर्मणि साफल्यं न अलभ्यत अत्र पश्यतु अत्र कर्मणि लट् लोट् लङ् नाम अक्रियत त्रयः प्रयोगाः अत्र वर्तन्ते कस्मिंश्चित् ग्रामे हरिदत्त नाम दरिद्रः ब्राह्मणः निवसति स्म तेन भिक्षु भिक्षावृत्त्या जीविका उपार्ज्यते स्म उपार्ज्यते कस्मिन् प्रयोगे अस्ति तेन उपार्ज्यते कर्मणि कर्मणि मध्ये कर्मणि किम् अस्ति लट् लङ् लोट् कर्मणि लट् कर्मणि लट् कर्मणि लट् उपार्ज्यते स्म करोति स्म तथैव उपार्ज्यते स्म यदा तया वृत्त्या तस्य परिवारस्य वृत्ति वृत्त्या वृत्ति वृत्ति इत्युक्ते यत् किमपि कार्यं करोति सा वृत्ति तस्य कर्मणि प्रयोगे किं भवति वृत्त्या यदा तया वृत्त्या तस्य परिवारस्य भरणपोषणं सम्यक् न समभवत् कस्मिन् लकारे अस्ति लङ् लकारे कस्मिन् प्रयोगे कर्तरि कर्तरि सम अभवत् समभवत् तदा तेन कृषिकार्यम् अक्रियत कस्मिन् प्रयोगे अस्ति अक्रियत लङ्लकार कर्मणि कर्मणि लङ् अस्ति कर्मणि लङ् कठिनं श्रमं कुर्वता अत्र कृषिकर्मणि साफल्यं न अलभ्यत तेन कृषिकर्माणि कर्मणि साफल्यं न अलभ्यत महोदय भरणपोषणम् इत्युक्ते किम् परिवारस्य भरणपोषणम् इत्युक्ते उदारनिर्वहणम् पालनपोषणम् इति स्वीकरोतु अधुना कस्य क्रमः अस्ति स्वप्ना महोदय भवती स्वीकरोतु दुर्दैवात् करोतु कृपया राजश्री महोदय भवती करोतु क्षम्यतां दुर्दैवात् दुर्दैवात् तस्य पक्वं शस्यमपि विनष्टम् एकदा चिन्तितः सः स्वक्षेत्रे कस्यचित् वृक्षस्य अधः शयानः आसीत् तदा तेन कश्चन विषधरः सर्पः अदृश्यत प्रथमं सः सर्पात् भीतः अभवत् अनन्तरं तेन चिन्तितं यत् अनेन सर्पेण मदीयं कृषिक्षेत्रं रक्ष्यते इदानीं यावत् मया एतस्य सम्मानः न विहितः मन्ये एतदर्थं शस्यं विनष्टं भवति इतः परं
मया एतस्य पूजार्चने विद्यातव्ये विधातव्ये विधा विधातव्ये इति सः निर्णीतवान्। हाँ, दुर्दैवात् तस्य पक्वं सस्यमपि विनष्टम्। महोदय ददातु विवरणं करोतु किञ्चित्। दुर्दैवात् तस्य सस्यं नष्टम् अभवत्। कृषिणा नष्टम् अभवत्। एकदा चिन्तितः सः स्वक्षेत्रे कस्यचित् वृक्षस्य अधः शयनः शयानः आसीत्। शयानः इत्युक्ते किम्? किञ्चित् विरामं स्वीकृत्य तत्र उप नाम तस्य अधः वृक्षस्य अधः शयनं कृतवान्। हा, शयनं कृतवान्। हा, तदा तेन कश्चन विषधरः सर्पः अदृश्यतः। सः कश्चन सर्पः दृष्टवान्। उत्तमम्। अग्रे प्रथमं सः सर्पात् भीतः। महोदय एकं निमिषं, विषधरः इत्युक्ते पॉइजनस्? हा, पॉइजनस्। हा, विषं धरति इति विषधरः। हा, प्रथमं सः सर्पात् प्रथमः सः भीतः आसीत् अभवत्। अनन्तरं तेन चिन्तितं यत् सः चिन्तितवान् अनेन सर्पेण मदीयं कृषिक्षेत्रं रक्ष्यते। तो सः चिन्तितवान् यः सर्प ये माने सर्प अनेन सर्पेण मया क्षेत्रं ये रक्ष्यते रक्ष्यते। हा, सर्पः मम क्षेत्रं रक्ष्यते। इदानीं यावत् मया एतस्य सम्मानः न विहितः। सर्पः मदीयं कृषिक्षेत्रं रक्षति। हा, इदानीं यावत् पर्यन्तं अहम् एतस्य सम्मानः न कृतवान् विहितः। तस्य सम्मानः न कृतवान्। मन्ये एतदर्थं सस्यं विनष्टं भवति। अहं सम्मानं न कृतवान् अतः नष्टं भवति। सस्यं नष्टं भवति। इतः परम् मया एतस्य पूजार्चने विधातव्ये। अहम् इदानीं सर्पस्य पूजां करणीयम्। अत्र एकः शब्दः अस्ति पूजार्चने। पूजार्चने तस्य विवरणं ददातु। पूजा अर्चने तृतीया अस्ति। तृतीया पूजार्चने न सप्तमी सारी पूजा अत्र। हा, अत्र समासः अस्ति पूजा अर्चनम्। पूजा अर्चनम्। हा, तत्र द्विवचने किं भवति? पूजा अर्चनं वृक्षं वनं वने वनानि अर्चनम् अर्चने अर्चनानि पूजा अर्चने। माता पितरौ अस्ति खलु तथैव पूजा अर्चने। पूजा अर्चने विधातव्यं विधातव्ये। विधातव्ये इत्युक्ते नाम करणीयं कर्तव्ये इति सः निर्णीतवान्। अग्रे कः पठति? कस्य क्रमः अस्ति? स्वप्ना महोदय। ततः ग्रामं गत्वा तेन ब्राह्मणेन दुग्धपूर्णः चषकः आनीयत। दुग्धचषकं सर्पस्य समक्षं स्थापयित्वा तेन सर्पः प्रार्थ्यत। भोः नागराज, भवतः उपस्थितिविषये मया न ज्ञातम्। अतः एव अज्ञानेन मया भवतः उपेक्षा आचरिता। इदानीं भवतः दर्शनं प्राप्य मया स्वजीवनं धन्यं मन्यते। भवता मदीया प्रार्थनाः श्रूयन्ताम्। भवता कृपया दुग्धं
स्वीक्रियताम् भवता मयि अनुग्रहः क्रियताम् एवं निवेदयता ब्राह्मणेन भूमौ दुग्धचषकः अस्थापयत् ततः तेन स्वगृहं अगम्यत परस्मिन् दिवसे क्षेत्रम् आगत्य ब्राह्मणेन दुग्धचषकः रिक्तः अदृश्यत परन्तु तत्र दुग्धस्थाने एका स्वर्णमुद्रा अदृश्यत ब्राह्मणेन सा स्वर्णमुद्रा सानन्दम् अगृह्यत किम् अभवत् इति वदतु सः ग्रामं गत्वा चषके दुग्धं स्थापितवान् अनन्तरं किं कृतवान् दुग्धचषकं सर्पस्य अत्र आनीयत इति अस्ति कस्मिन् प्रयोगे अस्ति महोदय कर्मणि वा कर्तरि आनीयत कर्तरि लङ् आनीयत अल्ल कर्मणि लङ् कर्मणि लङ् उत्तमं ब्राह्मणेन तेन ब्राह्मणेन दुग्धपूर्णकः चषकः आनीयतः दुग्धचषकं सर्पस्य समीक्षं स्थापयित्वा तेन सर्पः प्रार्थ्यत कस्मिन् लकारे अस्ति कर्मणि तु अस्ति एव परन्तु कस्मिन् लकारे अस्ति प्रार्थ्यत प्रार्थ्यत लङ्लकारे अस्ति खलु किं वदति भवतः उपस्थिति विषये मया न ज्ञातम् अतः एव अज्ञानेन मया भवतः उपेक्षा आचरिता नाम उपेक्षा कृता किमर्थम् उपेक्षा कृता सः नाम सः न जानाति नागराजः तत्र उपस्थितः अस्ति इति सः न जानाति इदानीं भवतः दर्शनं प्राप्य मया स्वजीवनं धन्यं मन्यते सर्वे अवगच्छन्ति वा भवता मदीया प्रार्थनाः मदीया इत्युक्ते मदीया मम अत्र वस्तुतः मदीयाः इति भवति नाम अत्र अपेक्षिता मदीयाः प्रार्थनाः श्रूयन्ताम् आई थिंक महोदय तत्र एकार वकार लोपः नियमः यकार पकार लोपः वा एकार वकार लोपः महोदय यकार वकार लोपः कुत्र अस्ति I mean like after doing yanta vanta desha sandhi some case the ruswaha gachati अत्र यान्तवान्तः तु नास्ति अत्र विसर्गः अस्ति खलु सन्धि अपि नास्ति अत्र विसर्गः देयर इज आई मीन लाइक आई रेड इन द बुक महोदय देयर इज एकार वकार लोप नियमः अस्ति यू कैन कॉल इट एज सन्धि आल्सो एकार वकार लोप अस्तु अधुना स्वीकुर्मः भवता मदीया प्रार्थनाः श्रूयन्ताम् अत्र पश्यतु मदीया प्रार्थना अत्र मदीयम् इति अस्ति खलु अत्र मदीयम् अस्ति मदीयम् अस्ति
मदीयं कृषिक्षेत्रं कृषिक्षेत्रं इति नपुंसकलिङ्गे अस्ति अतः मदीयं मदीया प्रार्थना मदीयं कृषिक्षेत्रं मदीया विनंती इति भवति मदी मदीया विनंती स्वप्ना महोदय दट विसर्ग लोपः तु मोस्ट प्रोबब्ली आई मीन लाइक इन मेनी केसेस इट हैपेंस ओनली इन श्लोकास महोदय अस्तु अधुना स्वीकुर्मः मदीया प्रार्थना श्रूयन्ताम् भवता कृपया दुग्धं स्वीक्रियताम् हा स्वप्ना महोदय भवता मयि अनुग्रह मयि अनुग्रह क्रियताम् अनुग्रह इत्युक्ते किम् ब्लेस हा उपकारम् हा किमपि उपकार्यं क्रियताम् मयि अत्र सप्तमी अस्ति मयि अनुग्रह क्रियताम् कस्मिन् अनुग्रह क्रियताम् मयि अनुग्रह क्रियताम् एवं निवेदयता एवं निवेदयता ब्राह्मणेन अत्र शत्रुशानच प्रत्यय अस्ति शत्रु प्रत्यय अस्ति निवेदयता ब्राह्मणेन भूमौ दुग्धचषक अस्थापयत महोदय महोदय हा भवता मम अनुग्रहं शुद्धं वा भवता मयि अनुग्रह क्रियताम् मम अशुद्धं वा मम हां मयि न मम अशुद्धं मम अनुग्रहं न मयि अनुग्रह क्रियताम् मयि अनुग्रह क्रियताम् यथा मयि विश्वसिति मयि आदरं कृतवान् तथैव मयि अनुग्रह क्रियताम् सः व्याकरणशास्त्रे निपुणः सः व्याकरणशास्त्रे कुशलः मम भवत्याम विश्वासः अस्ति तथैव भवति अनुग्रह सप्तमी योजनीया यम शुद्धं वा मह्यम मह्यम अनुग्रह क्रियताम मयि अनुग्रह इति एव योग्यं महोदय मयि एव योग्यं मयि अनुग्रह अग्रे हावर योर ब्लेसिंग्स ऑन मी एवं निवेदयता ब्राह्मणेन भूमौ दुग्धचषकः अस्थाप्यत कर्मणि लङ् लकार अस्ति अत्र निवेदयता इति शत्रु प्रत्यय अस्ति तृतीया विभक्तौ एकवचने निवेदयता ततः तेन स्वगृहम् अगम्यत परस्मिन् दिवसे इत्युक्ते अग्रिमे दिवसे क्षेत्रम् आगत्य ब्राह्मणेन दुर्जरिक्त अदृश्यत परत पुनः अत्र कर्मणि लङ् लकार पत्र परन्तु तत्र एक सुवर्ण मुद्रा अदृश्यत ब्राह्मणेन महोदय निवेदयता कथं शत्रु प्रत्ययः निवेदयन् नो चेत् निवेदय निवेदयन् निवेदयन्तौ निवेदयन्तः निवेदयन्तं निवेदयन्तौ निवेदत निवेदतः निवेदता निवेदद्भ्यां निवेदद्भ्यः निवेदद्भिः क्षम्यताम् अस्तु भवान् भवता निवेदयत निवेदयत अग्रे ब्राह्मणेन सा मुद्रा सानन्दम् अगृह्यत अग्रे कस्य क्रमः अस्ति द्वितीयः सरस्वती महोदय भवती पठतु अग्रे शीघ्रं पठतु ततः परं प्रतिदिनं ब्राह्मणेन सर्पाय दुग्धम् अर्प्यते स्म सर्पेण च ब्राह्मणाय स्वर्णमुद्रा प्रत्यर्प्यते स्म प्रत्यर्प्यते स्म एतेन क्रमशः ब्राह्मणस्य दारिद्र्यम् अपगतम् परन्तु तथापि तेन तैव श्रद्धया सर्पः
अपूजयत अपूज्यत अपूज्यत यू वांट मी टू या या गो अहेड एक एकदा ब्राह्मणेन ग्रामान ग्रामांतरम अगम्यत गमनात् पूर्वं तेन सर्पपूज्या विषये स्वपुत्रः बोधितः परस्मिन् तेन ब्राह्मणपुत्रेण एव सर्पः समर्चयत सर्पेण अपि यथा पूर्वं स्वर्णमुद्रा प्रत्यर्पिता हा अस्तु अग्रे दिनद्वयात् परं ब्राह्मणपुत्रेण चिन्तितम् अस्मिन् विले भव्यः स्वर्णमुद्रा मुद्राहु स्युः स्वर्णमुद्राः स्युः तेभ्यः एकैका आनीय सर्पेण अस्मभ्यं दीयते अतः अवश्यमेव सर्पं हत्वा एकस्मिन्नेव दिने सर्वाः स्वर्णमुद्राः गृहीतव्याः पर्याप्तम् अधुना अत्र झटिति विवरणं ददातु ततः परं प्रतिदिनं अत्र अर्प्यते स्म अर्प्यते अस्ति चेत् किम् अत्र कस्मिन् कर्मणि तु अस्ति एव परञ्च कस्मिन् लकारे अस्ति अर्प्यते लङ् लट्लकारे सर्पाय दुग्धम् अत्र सर्पाय सर्पेण च ब्राह्मणाय स्वर्णमुद्रा प्रति अर्प्यते प्रत्यर्प्यते स्म प्रति अर्प्यते सेम् अत्र एतेन क्रमशः ब्राह्मणाय दरिद्रम् अपगतम् इत्युक्ते किम् दारिद्र्यम् अपगतम् अपगतम् इत्युक्ते किम् नष्टं दारिद्र्यम् अपगतं नष्टं वा दारिद्र्यस्य निवारणं जातं दारिद्र्यम् अपगतम् अनन्तरं परन्तु तथापि तेन तयैव श्रद्धया सर्पः अपूज्यत ग्रामान्तरम् अगम्यत ग्रामात् पूर्वं तेन स्वपुत्र बोधितः अत्र ग्रामात् पूर्वं तेन सर्पपूजा विषये स्वपुत्रः बोधितः एषः क्त प्रत्ययः अस्ति वा सरस्वती महोदय अहं न जानामि महोदय बालकः पाठः बालकेन पाठः पठितः ब्राह्मणेन स्वपुत्रः बोधितः स्वपुत्रः बोधितः पूजा विषये परस्मिन् दिने बोधितः पठितः इत्युक्ते लङ्लकार कर्मणि प्रयोगम् हा कर्मणि प्रयोगे त प्रत्ययः अस्ति लङ्लकार लङ्लकार नास्ति त प्रत्ययः बोधितः बोधितवान् तत्र वान् त्यजतु बोधितं बोधितः बोधिता इति रूपं सिद्ध्यति But it is past tense, right? Past tense. Yeah, past tense. So when you say past tense, why is it not lung? Like when I think lung means past tense. Lung is past tense. You are right. Aduna balakah patham patitvan. Patitvan lung lakar asti va? Patitvan is noun. So no lakar. So tavatu asti khalu. Tavatu pratyay asti khalu. Lung lakar asti va? Lung lakar nasti. तथैव अत्र बोधितः इति क्त प्रत्ययः अस्ति लङ्लकार नास्ति यद्यपि लङ्लकारस्य भावः जनयति परञ्च लङ्लकार वस्तुतः नास्ति प्रत्ययः अस्ति खलु ओके राइट ओके थैंक यू
अग्रे सर्प पूजा ब्राह्मणे गामंदना समर्च्यत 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 सर्पेण यथा पूर्वं प्रत्यर्पिता अत्रापि त प्रत्यय अस्ति स्वर्ण मुद्रा प्रत्यर्पिता स्वर्ण मुद्राः प्रत्यर्पिता स्वर्ण नाणकं प्रत्यर्पितम् इति भविष्यति दिनद्वयात् परं ब्राह्मणपुत्रेण चिन्तितम् अस्मिन् बिले बहव्यः सुवर्ण मुद्राः स्युः अत्र बहव्यः कुतः आगच्छति सरस्वती महोदय तत्र बहु स्त्रीलिङ्गे किम् अस्ति भवी अस्ति खलु भवी नदीवत् भवी भव्यः भव्यः अस्ति खलु स्त्रीलिङ्गे विकल्परूपं बहु अपि अस्ति खलु बहवी अस्ति बहवी बहवी बहु बहु बहवी बहु बहु पुनः नपुंसकलिङ्गे अपि बहु नाम बहूनि वस्तूनि बहवः गुरवः बहवः शिक्षकः बहवः छात्रः छात्राः तथैव बहव्यः नद्यः बहव्यः स्वर्णमुद्राः बहव्यः स्वर्णमुद्राः स्युः स्युः इत्युक्ते किं विधिलिङ्ग् लकारस्य स्युः स्वर्णमुद्राः स्युः तेभ्यः तेभ्यः एकैका आनीय सर्पेण अस्मभ्यं दीयते अस्मभ्यम् इत्युक्ते किम् अस्मत् शब्दं चतुर्थी विभक्ति चतुर्थी विभक्ति बहुवचनम् तेभ्यः इत्युक्ते केभ्यः तेभ्यः एकैका केभ्यः आनीय विलेभ्यः खलु विलेभ्यः अत्र तेभ्यः इत्युक्ते तेभ्यः आनीय केभ्यः आनीय स्वर्णमुद्रा आनीय स्वर्णमुद्राम् आनीय परञ्च केभ्यः आनीय कुतः आनीय विलेभ्यः आनीय तत्र पञ्चमी अस्ति वा चतुर्थी अस्ति तेभ्यः आनीय तेभ्यः आनीय सर्पेण अस्मभ्यं दीयते पञ्चमी बहुवचनम् हा बहुवचनम् अत्र विलेभ्यः इति स्वीकरोतु तेभ्यः आनीय पूर्ववाक्यं विले एकवचनम् अत्र तेभ्यः इत्युक्ते विलेभ्यः इति भवति यदा स्वर्णमुद्रा सन्ति तर्हि किं भवति ताभ्यः इति भवति खलु स्वर्णमुद्राः सन्ति चेत् ताभ्यः एकैक स्वीकृत्य इति भवति परञ्च तेभ्यः अस्ति अतः विलेभ्यः इति स्वीकरणीयः सम टाइपो मिस्टेक अस्ति इति अहं चिन्तयामि महोदय ताभ्यः एकैका आनीय सर्पेण तस्मात् एकैका आनीय तस्याः एकैका आनीय स्वर्णमुद्राः सन्ति खलु ताभ्यः इति भविष्यति अत्र न महोदय विला विला विले ईदर् इट् शुड् बि नपुंसकलिङ्ग आर् पुल्लिङ्ग विलः आर् विलम् ऐ डोण्ट् नो विले विलात्
No, so what he's saying is out of those Swarna Mudra, he's taking one of them each. So it is Swarna Mudra, not Vilya. Out of those many Swarna Mudra, he's taking one of them. So it should be either Tabhya or Tabhya. Asya. Tabhya. It should be Tabhya. Astu. Tabhya. Tabhya. Swarna Mudra diyate. Swarna Mudra diyate. Atah avashyam eva sarpam hatva ekasmin eva dine. सर्वाः स्वर्ण मुद्राः ग्रहितव्याः ग्रहितव्याः ग्रहितव्या इति शब्दं कुतः आगच्छति सरस्वती महोदय गृहिणी बिकॉज स्वर्ण मुद्रा स्त्रीलिंगं सो ग्रहितव्या ग्रहितव्या लंगलक लंगत प्रत्यय तवतु तवतु प्रत्यय कर्मणि प्रयोग तवतु नास्ति महोदय कर्मणि अस्ति खलु कर्मणि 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 तव प्रत्यय अप्रत्यय या त नहि गृहितव्य तव्य तव्य प्रत्यय तव्य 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 लक्ष्मी महोदय आई हैव टू लीव अस्तु समापयामः एक निमिष एव अस्तु तर्हि तस्य विवरणं जातम् अग्रिमे कक्षायां धन्यवादः महोदय चिन्ता नास्ति अस्ति वा प्रश्न अस्ति वा कोऽपि अधुना नास्ति चेत् समापयामः कक्षां समापयामः प्रश्नः अस्ति वा राममूर्ति महोदय नहीं महोदय किञ्चित् संशयम् अस्ति अग्रिम अग्रिमे अग्रिमे वर्गे अग्रिमे तस्य निवारणं कुर्मः अस्तु शान्तिमन्त्रेण समापयामः कः गायति इन्द्र महोदय भवति गायतु शान्तिमन्त्र ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः सर्वेभ्यः पुनर्मिलामः धन्यवादः पुनर्मिलामः अग्रिमे अग्रिमे सप्ताहे कक्षा नास्ति महोदय सर्वे तस्मात् परं भविष्यति गुड गुड ओके धन्यवादः गृहकार्यमपि नास्ति गृहकार्यं दास्यामि निश्चयेन अस्तु अस्तु धन्यवादः धन्यवादः धन्यवादः